महिन्मः पन्थानं मदनपरिपन्थि प्रणयिनी प्रभुर्निर्णेतुं ते भवति यतमानोऽपि कतमः तथापि श्रीकाञ्ची विहृतिरसिके कोऽपि मनसो विपाकस्त्वत्पादस्तुतिविधिषु जल्पाकयति माम् गळग्राही पौरन्दरपुरवनी पल्लवरुचां धृतप्राथम्यानामरुणमः सामादिमगुरुः समिन्धे बन्धूकस्तबकसहयुध्वादिशि दिशि प्रसर्पन् कामाक्ष्याश्चरणकिरणानामरुणिमा मराळीनां यानाभ्यसनकलनामूलगुरवे दरिद्राणां त्राणव्यतिकरसुरोध्यानपटवे तमस्काण्डप्रौढिप्रकटनतिरस्कारपटवे जनोऽयं कामाक्ष्याश्चरणनलिनाय स्पृहयते वहन्ती सैन्दूरीं सरणिमवनम्रामरपुरी पुरन्ध्री सीमन्ते कविकमलबालार्कसुषमा त्रयी सीमन्तिन्यात्सनतटनिचोळारुणपटी विभान्ति कामाक्ष्याः पदनलिनकान्तिर्विजयते प्रणम्रीभूतस्य प्रणयकलहत्रस्तमनसः स्मरारातेश्चूडानियतिगृहमेधीः मकरः ययोत्सान्ध्याकान्तिं विहति सुषमाभिश्चरणयोः तयोर्मे कामाक्ष्या हृदयमपतन्द्रं विहरताम्।